सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहं पाणिनिप्रवेशाय सिद्धान्तकौमुदीं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनिप्रवेशाय लघुसिद्धान्तकौमुदीम् अस्माभिः भूसत्तायाम् इति धातुविषये ह्यः लिट्लकारः अस्माभिः दृष्टः वर्तते। लिट्लकारः समापितः, इदानीं लुट्लकारः आरभ्यते। तत्र भूसत्तायाम् इति धातोः लिट्लकारविवक्षायां लिट्लकारविधायकं सूत्रमाह अनद्यतने लुट् इति। अनद्यतने लुट् इति पदच्छेदः द्विपदम् इदं सूत्रम्। अनद्यतने इति अनद्यतना इति शब्दस्य सप्तमी विभक्ति एकवचनं, लुट् इति प्रथमा विभक्ति एकवचनं विधीयमानम् अनेन सूत्रेण लुट्लकारः विधीयते। न अत्र अनद्यतने इत्यत्र समासः वर्तते। न अद्यतनम् अनद्यतनं तस्मिन् अनद्यतने इति। नै इति सूत्रेण नै तत्पुरुषसमासः। अत्र अनुवृत्तिः भविष्यति गम्यादयः इति सूत्रात् भविष्यति इति पदमनुवर्तते। धातोः इति अधिकृतं, धातोः इति पञ्चम्यन्तम्। अस्य सूत्रस्य अर्थः भविष्यति अनद्यतने अर्थे धातोः लुट् स्यात् इति। भविष्यति इति अनद्यतने इत्यत्र अन्वेति। भविष्यति अनद्यतने अर्थे धातोः लुट्लकारः भवति। नाम अद्यतन भविष्यत्काले लुट्लकारः न प्रयोक्तव्यः। भविष्यत्काले अनद्यतने श्वः परश्वः आगामि मासे आगामि वर्षे दशवर्षानन्तरं तादृशसमये तादृशकालेषु अयं लुट्लकारः भवति। अत्र मतभेदः वर्तते। श्वः भविष्यत्काले एव अयं लकारः प्रयोक्तव्यः इति केचन कथयन्ति। लुट्लकारे भूधातोः लुट्लकारविवक्षायां भू लुट् इति स्थिते टकारस्य हलन्त्यम् उकारस्य उपदेशे जनुनासिकेदित्यनेन इत्संज्ञायां भूलु इति जाते। इदानीं लस्य इत्यधिकृत्य तिप्तश्जिसिप्तस्तमिभ्वस्मस्तातां झतासातां ध्वमिड्वहिमहिम् इति सूत्रेण परस्मैपदे प्रथमपुरुष एकवचनविवक्षायां ति प्रत्यये भूति इति जाते। ति इति प्रत्ययस्य तिंशित् सार्वधातुकम् इति सूत्रेण सार्वधातुकसंज्ञायां कर्तरिषप् इति सूत्रेण शब्विकरणप्रत्ययः अत्र प्राप्नोति। शब्विकरणप्रत्यये प्राप्ते तद् अपवादतया अत्र तास् विकरणप्रत्ययः वक्तव्यः। तर्हि तास् विकरणप्रत्ययविधायकं सूत्रं किम् इति चेत् अग्रे उच्यते स्यतासील् लुटोः इति। अनेन सूत्रेण तास् विकरणप्रत्ययः विधीयते। स्यतासि लृलुटोः इति पदच्छेदः द्विपदम् इदं सूत्रम्। स्यतासि इति इकारान्तशब्दस्य प्रथमा विभक्तिद्विवचनं, लृलुटोः इति लृलुट् इति शब्दस्य सप्तमी विभक्तिद्विवचनं। स्यतासि इत्यत्रापि समासः वर्तते, लृलुटोः इत्यत्रापि समासः वर्तते। तथा हि स्यश्च तासिश्च स्यतासि इति एतयोः इति इतरेतरयोगद्वन्द्वः चार्थे द्वन्द्वः इति सूत्रेण समासः स्यतासि इति। ला च लुट् च लृलुटौ तयोः लृलुटोः इति सप्तमी विभक्ति द्विवचनम्। अत्रापि इतरेतरयोगद्वन्द्वः समासः चार्थे द्वन्द्वः इति सूत्रेणैव। अनुवृत्तिः धातोः इति अधिक्रियते। धातोः इति पञ्चम्यन्तं, पञ्चमी विभक्ति एकवचनं। लृलुटोः इति सप्तमी श्रवणात् तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते। एवञ्च स्यतासि लृलुटोः इति सूत्रस्य अर्थः धातोः स्यतासि एतौ प्रत्ययौ स्तः लृलुटोः परतः इति। धातोः परे लुट्लकारः अस्ति चेत् तास् इति प्रत्ययः, लृट्लकारः अथवा लृङ्लकारः अस्ति चेत् स्य इति विकरणप्रत्ययश्च भवति। सूत्रे स्यतासि लृलुटोः इति सूत्रे लृलुटोः इति उक्तं। लृ इति गृहीतः वर्तते। अतः अत्र सूत्रे लृ इत्यनेन लृट्लकारः एवं लृङ्लकारश्च गृह्यते।
सूत्रे लृ इति लृट् लृङोः सामान्येन ग्रहणं कृतं वर्तते। अयं तास् एवं स्या इति प्रत्ययः न षित् यथा शप् इत्यत्र शकारस्य लशक्वतद्धिते इत्यनेन इत्संज्ञा वर्तते तद्वत् तास् इत्यत्र शकारः एव नास्ति, स्या इत्यत्रापि शकारः नास्ति, अतः अयं षत् नास्ति, षित् नास्ति। अतः अयं तास् स्या वा षित् नास्ति इति कृत्वा तिंशित् सार्वधातुकम् इति सूत्रेण सार्वधातुकसंज्ञा न भवति, सार्वधातुकसंज्ञा भवितुं नार्हति। अतः तास् इत्यस्य स्या इत्यस्य च आर्धधातुकसंज्ञा वक्तव्या। तर्हि आर्धधातुकसंज्ञा केन सूत्रेण भवति, आर्धधातुकसंज्ञा विधायकं सूत्रं किम् इति जिज्ञासायाम् उच्यते आर्धधातुकं शेषः इति। अत्र पदच्छेदः आर्धधातुकं शेषः इति पदच्छेदः द्विपदं सूत्रम् आर्धधातुकम् इति प्रथमा विभक्ति एकवचनं विधीयमानम् अनेन आर्धधातुकसंज्ञा विधीयते। शेषः इति शेष इति शब्दस्य प्रथमा विभक्ति एकवचनं धातोः इति सूत्रम् अत्र अधिक्रियते, पंचमी विभक्ति एकवचनान्तं पदम् अनुवर्तते। तिंशित् सार्वधातुकम् इति सूत्रात् तिंशित् इति अनुवर्तते। एवञ्च आर्धधातुकं शेषः इति सूत्रस्य अर्थः शेषः इत्युक्ते उक्तादन्यशेषः। गतकक्षासु अस्माभिः दृष्टं शेषे प्रथमः इत्यत्र उक्तादन्यशेषः। तर्हि प्रकृते कः उक्तः इति चेत् तिंशित् सार्वधातुकम् इत्यनेन तिङः शितश्च सार्वधातुकसंज्ञा उक्ता। लिट् च इति सूत्रेण लिटः आर्धधातुकसंज्ञा विहिता वर्तते। एवञ्च लिट् भिन्नः तिंशित् भिन्नः शेषः भवति। तिङ् भिन्नः शित् भिन्नः लिट् लकार प्रत्यय भिन्नः धातोः इति अधिकारे विहितः प्रत्ययः आर्धधातुकसंज्ञः स्यात्। तदेव उच्यते तिंशिद्भ्यः अन्यः धातोः इति विहितः प्रत्ययः एतत् संज्ञः स्यात् इति। एवञ्च प्रकृते भू ति इत्यवस्थायां ति इत्यस्य सार्वधातुकसंज्ञायां शपि प्राप्ते तदपवादतया सितासिल् लुटोः इत्यनेन तास् विकरणप्रत्यये भू तास् ति इति जाते। इदानीम् अयं तास् न शित् नापि तिङ् नापि लिट्, अतः शेषः जातः। अतः आर्धधातुकं शेषः इति सूत्रेण आर्धधातुकसंज्ञायां भू तास् ति इति स्थिते। इदानीम् आर्धधातुकस्य इड्वलादेः इति एकं सूत्रम् अस्माभिः गतदिने अधीतमस्ति। आर्धधातुकस्य इड्वलादेः वलादेः आर्धधातुकस्य इडागमः स्यात्। अयं वलादिः वल् प्रत्याहारे तकारः वर्तते। वलादेः अयम् आर्धधातुकः, अतः वलादेः आर्धधातुकस्य इट् इति आगमः भवति। इट् टित् टित्वात् आद्यन्तौ टकितौ इति सूत्रेण तास् इत्यस्य आद्यवयवत्वेन इडागमः भवति। एवम् इडागमः भवति चेत् अनुबन्धलोपे भू इ तास् ति इति जाते। इदानीं ति इति प्रत्ययस्य डा इति आदेशः वक्तव्यः। अतः डा आदेशविधायकं सूत्रमाह लुटः प्रथमस्य डारौ रसः इति। लुटः प्रथमस्य डारौ रसः इति पदच्छेदः त्रिपदम् इदं सूत्रं। लुटः इति लुट् इति शब्दस्य षष्ठी विभक्ति एकवचनं, प्रथमस्य इति प्रथम इति शब्दस्य षष्ठी विभक्ति एकवचनं, डारौ रसः इति डारौ रस् इति शब्दस्य प्रथमा विभक्ति बहुवचनं विधीयमानम्। अनेन सूत्रेण डारौ रस् इति एते त्रयः आदेशाः विधीयन्ते। विग्रहः डारौ रसः इत्यत्र समासः वर्तते, अतः अत्र विग्रहः डाश्च रौश्च रश्च इति इतरेतरयोगद्वन्द्वः चार्थे द्वन्द्वः इति सूत्रेण अत्र समासः। लुटः प्रथमस्य डारौ रसः इति सूत्रस्य अर्थः इत्थं फलति डा रौ रस् एते क्रमात् स्युः इति। तत्र यथासङ्ख्यमनुदेशः समानाम् इति सूत्रेण तिप्तश्झि इति एतेषु स्थानेषु डारौ रस् इति त्रयः आदेशाः भवन्ति। तथा हि
ति इति प्रत्ययस्य स्थाने डा इति आदेशः, तास् इति प्रत्ययस्य स्थाने रौ इति आदेशः, झि इति प्रत्ययस्य स्थाने रस् इति आदेशः भवति। एवञ्च भू इ तास् डा इति जाते डा इति अयम् इदानीं प्रत्ययः जातः चुटु इति सूत्रेण प्रत्ययाद्दु चुटु इतौ स्तः इति ड इत्यस्य इत्संज्ञा भवति। तदनन्तरं तस्य लोपः इत्यनेन लोपश्च भवति। लोपः भवति चेत् आ इति अवशिष्यते। भू इ तास् आ इति जाते इदानीम् अत्र तास् इत्यत्र आस् इत्यस्य लोपः वक्तव्यः। अयं डु इत् यस्य सः डित् इति अयम् आकारः डित्, डु इत्यस्य सः डित् अयम् आकारः डित्, अतः डित्वात् इदानीं टेः इति सूत्रेण आस् इति भसंज्ञकस्य लोपः भवति। किन्तु अत्र आस् तास् इत्यस्य भसंज्ञा नास्ति। भसंज्ञा तु अष्टाध्याय्यां चतुर्थाध्याये स्वौजस् इति आरभ्य ये अजादिप्रत्ययाः सन्ति तेषु प्रत्ययेषु परेषु पूर्वस्य भ इति संज्ञा भवति। इदानीम् अयं डा चतुर्थाध्यायेषु नास्ति। अयं डा इति आदेशः द्वितीयाध्यायस्य चतुर्थपादे वर्तते। नाम लुटः प्रथमस्य डारूरसः इति सूत्रं द्वितीयाध्यायस्य चतुर्थपादे वर्तते, अतः भसंज्ञा नास्ति। तर्हि डित्वं व्यर्थं। तत् डित्करणसामर्थ्यात् अभस्यापि टेः लोपः भवति इति ज्ञापयति। एवञ्च टी भागः अत्र अचोन्त्यादि टी इत्यनेन आस् इत्यस्य टी संज्ञा वर्तते, तस्य लोपे भू इ तु आ इति जातम्। एवं जाते इदानीं सार्वधातुकार्धधातुकयोः इगन्तस्याङ्गस्य गुणः स्यात् सार्वधातुकार्धधातुकयोः परयोः। इगन्तमङ्गमस्ति अतः तस्य गुणः भवति। भो इ तु आ एचोयवायावः इत्यनेन अवादेशः भव इ तु आ भविता इति रूपं सिद्ध्यति। लुट्लकारस्य प्रथमपुरुषद्विवचनविवक्षायाम् अनद्यतने लुट् इति सूत्रेण भूधातोः लुट्लकारः भू लुट् इति स्थिते अनुबन्धलोपे भूलु इति जाते लस्य इत्यधिकृत्य इदानीं तिप्तश्जि इत्यादि सूत्रेण तस् इति प्रत्ययः भू तस् इति जाते। इदानीं तस् इत्यस्य सार्वधातुकसंज्ञायां कर्तरिषप् इत्यनेन शब्विकरणप्रत्ययः प्राप्तः। अयं न शब्विकरणप्रत्ययः प्राप्तः तदपवादतया स्यतासील्दुल्लुटोः इत्यनेन तास् विकरणप्रत्ययः विधीयते। भू तास् तस् इति जाते। इदानीं तास् इत्यस्य आर्धधातुकं शेषः इत्यनेन आर्धधातुकसंज्ञायाम् आर्धधातुकस्य इड्वलादेः इत्यनेन इडागमे अनुबन्धलोपे भू इ तास् तस् इति जाते। इदानीं सार्वधातुकार्धधातुकयोः इत्यनेन भू इत्यस्य उकारस्य गुणे भो इ तास् तस् इति जाते। एचोयवायावः इत्यनेन अवादेशे भव इ तास् तस् भवितास् तस् इति जाते। लुटः प्रथमस्य डारूरसः एते क्रमात् स्युः इति तस् स्थाने रौ इति आदेशे भवितास् रौ इति जाते। इदानीम् अत्र सकारस्य लोपः वक्तव्यः। तदर्थं सूत्रमाह ऋच इति ततः प्राक् तासस्त्योर्लोपः इति सूत्रम् अस्माभिः अध्येतव्यमस्ति। अतः तासस्त्योर्लोपः इति सूत्रं पाठ्यते। तासस्त्योः लोपः इति पदच्छेदः द्विपदं सूत्रं। तासस्त्योः इति षष्ठीविभक्तिद्विवचनं, लोपः इति प्रथमाविभक्ति एकवचनं विधीयमानम्। अनेन सूत्रेण लोपः विधीयते। तासस्त्योः इत्यत्र समासः वर्तते। ताश्च अस्तिश्च इति चार्थे द्वन्द्वः इति सूत्रेण इतरेतरयोगद्वन्द्वः तयोः तासस्त्योः इति। अत्र तास् इत्यनेन तास् विकरणप्रत्ययः गृह्यते। लुट्लकारे इदानीम् अस्माभिः दृष्टः प्रत्ययः। अस्ति इत्यनेन अस् भुवि इति धातुः गृह्यते। सस्यार्धधातुके इति सूत्रात् सः इति षष्ठ्यन्तं पदम् अनुवर्तते। एवं सि इति सप्तम्यन्तं पदम् अनुवर्तते। एवञ्च तासस्त्योर्लोपः इति सूत्रार्थः इत्थं फलति। तासेरस्तेश्च सस्य लोपः स्यात् साधु प्रत्यये परे इति। प्रकृते
तासेरस्तेश्च तास् अस्ति तासेरस्तेश्च लोपः स्यात् साधु प्रत्यये परे इति उक्तम्। अयं रादिप्रत्ययः वर्तते, अतः तासस्त्योर्लोपः इति सूत्रेण अस्य सकारस्य लोपः न भवति। अतः रादौ प्रत्यये परे सकारस्य लोपविधानार्थं सूत्रमाह ऋचा इति। ऋच इति द्विपदं सूत्रं। ऋ इति ऋ इति शब्दस्य सप्तमी विभक्ति एकवचनं, च इति अव्ययम्। अनेन सूत्रेण लोपः विधीयते। सस्यार्धधातुके इति सूत्रात् सः इति षष्ठ्यन्तं पदं, सि इति सप्तम्यन्तं च पदम् अनुवर्तते। तासस्त्योर्लोपः इति सम्पूर्णं सूत्रम् अत्र अनुवर्तते। एवञ्च ऋच इति सूत्रस्य अर्थः इत्थं फलति, तासेरस्तेश्च सस्य लोपः स्यात् रादौ प्रत्यये परे इति। अत्र सि इति नानुवर्तते, मया अन्यथा उक्तं। सस्यार्धधातुके इति सूत्रात् सि इति नानुवर्तते, सः इत्येव अनुवर्तते। तासेरस्तेश्च सस्य लोपः स्यात् रादौ प्रत्यये परे इति। अत्र पश्यतु, भवितास् रौ इति जाते इदानीम् अयं रादिप्रत्ययः वर्तते। तादृशरादिप्रत्यये परे सकारस्य ऋच इति सूत्रेण लोपे भविता रौ मेलने भवितारौ इति रूपं सिद्ध्यति। अग्रिमकक्षायां वयम् अग्रे पठामः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।